सत्यं भरं ब्रह्मपुरुषं कृष्णपिङ्गलं ऊर्ध्वरे दन्धिरो भाग विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो प्रचोदयात्। ॐ नारायणाय तन्नो विष्णु हिरण्यवर्णाम हरिणीं सुवर्णरदधस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातभेदो ममावह। हिरण्यं विन्धेयं कामस्वम्बुरुषानः अश्वपूर्वं रथमध्याम् अस्तिनाथ प्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्माध्यमस्य भाग्याः लक्ष्मीः उवैदु मां देवसः कीर्तिश्च मणिना सह प्रादर्भोदस्मिराश्रेष्ठ्यन् कीर्तिमृद्ध्यं दधातु मे चुत्पिबासामलां झट्टाम् अलक्ष्मीर्नाशयाम्यहम् अबोधिमदमृद्ध्यं च सर्वान्निर्नुदमे गृहात् गन्धद्वारान्धुरा।